ॐ श्रीगणेशाय नमः। श्रीवागीश्वर्यै नमः। श्रीप्रसन्नाञ्जनेयाय नमः। हनुमत्मङ्गलाष्टकम्। भास्वद्वानररूपाय वायुपुत्राय धीमते अञ्जनीगर्भजाताय आञ्जनेयाय मङ्गलम्। सूर्यशिष्याय शूराय सूर्यकोटिप्रकाशिने सुरेन्द्रादिभिर्वन्द्याय आञ्जनेयाय मङ्गलम्। रामसुग्रीवसन्धात्रे रामायार्पितचेतसे रामनामैकनिष्ठाय राममित्राय मङ्गलम्। मनोजवेन गन्त्रे च समुद्रोल्लङ्घनाय च मेनाकार्चितपादाय रामदूताय मङ्गलम्। निर्जितसुरसायास्मै संहृतसिंहिकाशवे लङ्किनी गर्वभङ्गाय रामदूताय मङ्गलम्। हृतलङ्केशवर्गाय लङ्कादहनकारिणे सीताशोकविनाशाय रामदूताय मङ्गलम्। भीभत्सरणरङ्गाय दुष्टदैत्यविनाशिने रामलक्ष्मणवाहाय रामभृत्याय मङ्गलम्। धृतसञ्जीवहस्ताय कृतलक्ष्मणजीविने भृतलङ्कासुरार्ताय रामभटाय मङ्गलम्। जानकी रामसन्धात्रे जानकील्लादकारिणे हृतप्रतिष्ठितरामाय रामदासाय मङ्गलम्। रम्ये धर्मपुरीक्षेत्रे नृसिंहस्य च मन्दिरे विलसद्रामनिष्ठाय वायुपुत्राय मङ्गलम्। गायन्तं राम रामेति भक्तं तं रक्षकाय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम्। विश्वलोकसुरक्षाय विश्वनाथन्ताय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम्। भास्वद्वानररूपाय वायुपुत्राय धीमते अञ्जनीगर्भजाताय आञ्जनेयाय मङ्गलम्। सूर्यशिष्याय शूराय सूर्यकोटिप्रकाशिने सुरेन्द्रादिभिर्वन्द्याय आञ्जनेयाय मङ्गलम्। रामसुग्रीवसन्धात्रे रामायार्पितचेतसे रामनामैकनिष्ठाय राममित्राय मङ्गलम्। मनोजवेन गन्त्रे च समुद्रोल्लङ्घनाय च मेनाकार्चितपादाय रामदूताय मङ्गलम्। निर्जितसुरसायास्मै संहृतसिंहिकाशवे लङ्किनी गर्वभङ्गाय रामदूताय मङ्गलम्। हृतलङ्केशवर्गाय लङ्कादहनकारिणे सीताशोकविनाशाय रामदूताय मङ्गलम्। भीभत्सरणरङ्गाय दुष्टदैत्यविनाशिने रामलक्ष्मणवाहाय रामभृत्याय मङ्गलम्। धृतसञ्जीवहस्ताय कृतलक्ष्मणजीविने भृतलङ्कासुरार्ताय रामभटाय मङ्गलम्। जानकी रामसन्धात्रे जानकील्लादकारिणे हृतप्रतिष्ठितरामाय रामदासाय मङ्गलम्।
रम्ये धर्मपुरीक्षेत्रे नृसिंहस्य च मन्दिरे विलसद्रामनिष्ठाय वायुपुत्राय मङ्गलम् गायन्तं राम रामेति भक्तं तं रक्षकाय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम् विश्वलोकसुरक्षाय विश्वनाथन्ताय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम् स्वद्वानररूपाय वायुपुत्राय धीमते अञ्जनीगर्भजाताय आञ्जनेयाय मङ्गलम् सूर्यशिष्याय शूराय सूर्यकोटिप्रकाशिने सुरेन्द्रादिभिर्वन्द्याय आञ्जनेयाय मङ्गलम् रामसुग्रीवसन्धात्रे रामायार्पितचेतसे रामनामैकनिष्ठाय राममित्राय मङ्गलम् मनोजवेन गन्त्रे च समुद्रोल्लङ्घनाय च मेनाकार्चितपादाय रामदूताय मङ्गलम् निर्जितसुरसायास्मै संहृतसिंहिकाशवे लङ्किनी गर्वभङ्गाय रामदूताय मङ्गलम् हृतलङ्केशवर्गाय लङ्कादहनकारिणे सीताशोकविनाशाय रामदूताय मङ्गलम् भीभत्सरणरङ्गाय दुष्टदैत्यविनाशिने रामलक्ष्मणवाहाय रामभृत्याय मङ्गलम् धृतसञ्जीवहस्ताय कृतलक्ष्मणजीविने भृतलङ्कासुरार्ताय रामभटाय मङ्गलम् जानकी रामसन्धात्रे जानकील्लादकारिणे हृतप्रतिष्ठितरामाय रामदासाय मङ्गलम् रम्ये धर्मपुरीक्षेत्रे नृसिंहस्य च मन्दिरे विलसद्रामनिष्ठाय वायुपुत्राय मङ्गलम् गायन्तं राम रामेति भक्तं तं रक्षकाय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम् विश्वलोकसुरक्षाय विश्वनाथन्ताय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम् स्वद्वानररूपाय वायुपुत्राय धीमते अञ्जनीगर्भजाताय आञ्जनेयाय मङ्गलम् सूर्यशिष्याय शूराय सूर्यकोटिप्रकाशिने सुरेन्द्रादिभिर्वन्द्याय आञ्जनेयाय मङ्गलम् रामसुग्रीवसन्धात्रे रामायार्पितचेतसे रामनामैकनिष्ठाय राममित्राय मङ्गलम् मनोजवेन गन्त्रे च समुद्रोल्लङ्घनाय च मेनाकार्चितपादाय रामदूताय मङ्गलम् निर्जितसुरसायास्मै संहृतसिंहिकाशवे लङ्किनी गर्वभङ्गाय रामदूताय मङ्गलम् हृतलङ्केशवर्गाय लङ्कादहनकारिणे सीताशोकविनाशाय रामदूताय मङ्गलम् भीभत्सरणरङ्गाय दुष्टदैत्यविनाशिने रामलक्ष्मणवाहाय रामभृत्याय मङ्गलम् धृतसञ्जीवहस्ताय कृतलक्ष्मणजीविने
भृतलङ्कासुरार्ताय रामभटाय मङ्गलम् जानकी रामसन्धात्रे जानकील्लादकारिणे हृतप्रतिष्ठित रामाय रामदासाय मङ्गलम् रम्ये धर्मपुरीक्षेत्रे नृसिंहस्य च मन्दिरे विलसद्रामनिष्ठाय वायुपुत्राय मङ्गलम् गायन्तं राम रामेति भक्तं तं रक्षकाय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम् विश्वलोकसुरक्षाय विश्वनाथन्ताय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम् स्वद्वानररूपाय वायुपुत्राय धीमते अञ्जनीगर्भजाताय आञ्जनेयाय मङ्गलम् सूर्यशिष्याय शूराय सूर्यकोटिप्रकाशिने सुरेन्द्रादिभिर्वन्द्याय आञ्जनेयाय मङ्गलम् रामसुग्रीवसन्धात्रे रामायार्पितचेतसे रामनामैकनिष्ठाय राममित्राय मङ्गलम् मनोजवेन गन्त्रे च समुद्रोल्लङ्घनाय च मेनाकार्चितपादाय रामदूताय मङ्गलम् निर्जितसुरसायास्मै संहृतसिंहिकाशवे लङ्किनी गर्वभङ्गाय रामदूताय मङ्गलम् हृतलङ्केशवर्गाय लङ्कादहनकारिणे सीताशोकविनाशाय रामदूताय मङ्गलम् भीभत्सरणरङ्गाय दुष्टदैत्यविनाशिने रामलक्ष्मणवाहाय रामभृत्याय मङ्गलम् धृतसञ्जीवहस्ताय कृतलक्ष्मणजीविने भृतलङ्कासुरार्ताय रामभटाय मङ्गलम् जानकी रामसन्धात्रे जानकील्लादकारिणे हृतप्रतिष्ठित रामाय रामदासाय मङ्गलम् रम्ये धर्मपुरीक्षेत्रे नृसिंहस्य च मन्दिरे विलसद्रामनिष्ठाय वायुपुत्राय मङ्गलम् गायन्तं राम रामेति भक्तं तं रक्षकाय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम् विश्वलोकसुरक्षाय विश्वनाथन्ताय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम् स्वद्वानररूपाय वायुपुत्राय धीमते अञ्जनीगर्भजाताय आञ्जनेयाय मङ्गलम् सूर्यशिष्याय शूराय सूर्यकोटिप्रकाशिने सुरेन्द्रादिभिर्वन्द्याय आञ्जनेयाय मङ्गलम् रामसुग्रीवसन्धात्रे रामायार्पितचेतसे रामनामैकनिष्ठाय राममित्राय मङ्गलम् मनोजवेन गन्त्रे च समुद्रोल्लङ्घनाय च मेनाकार्चितपादाय रामदूताय मङ्गलम् निर्जितसुरसायास्मै संहृतसिंहिकाशवे लङ्किनी गर्वभङ्गाय रामदूताय मङ्गलम् हृतलङ्केशवर्गाय लङ्कादहनकारिणे सीताशोकविनाशाय रामदूताय मङ्गलम्
भीभत्सरणरङ्गाय दुष्टदैत्यविनाशिने रामलक्ष्मणवाहाय रामभृत्याय मङ्गलम् धृतसञ्जीवहस्ताय कृतलक्ष्मणजीविने भृतलङ्कासुरार्ताय रामभटाय मङ्गलम् जानकी रामसन्धात्रे जानकील्लादकारिणे हृतप्रतिष्ठितरामाय रामदासाय मङ्गलम् रम्ये धर्मपुरीक्षेत्रे नृसिंहस्य च मन्दिरे विलसद्रामनिष्ठाय वायुपुत्राय मङ्गलम् गायन्तं राम रामेति भक्तं तं रक्षकाय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम् विश्वलोकसुरक्षाय विश्वनाथन्ताय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम् अश्वद्वानररूपाय वायुपुत्राय धीमते अञ्जनीगर्भजाताय आञ्जनेयाय मङ्गलम् सूर्यशिष्याय शूराय सूर्यकोटिप्रकाशिने सुरेन्द्रादिभिर्वन्द्याय आञ्जनेयाय मङ्गलम् रामसुग्रीवसन्धात्रे रामायार्पितचेतसे रामनामैकनिष्ठाय राममित्राय मङ्गलम् मनोजवेनगन्त्रे च समुद्रोल्लङ्घनाय च मेनाकार्चितपादाय रामदूताय मङ्गलम् निर्जितसुरसायास्मै संहृतसिंहिकाशवे लङ्किनी गर्वभङ्गाय रामदूताय मङ्गलम् हृतलङ्केशवर्गाय लङ्कादहनकारिणे सीताशोकविनाशाय रामदूताय मङ्गलम् भीभत्सरणरङ्गाय दुष्टदैत्यविनाशिने रामलक्ष्मणवाहाय रामभृत्याय मङ्गलम् धृतसञ्जीवहस्ताय कृतलक्ष्मणजीविने भृतलङ्कासुरार्ताय रामभटाय मङ्गलम् जानकी रामसन्धात्रे जानकील्लादकारिणे हृतप्रतिष्ठितरामाय रामदासाय मङ्गलम् रम्ये धर्मपुरीक्षेत्रे नृसिंहस्य च मन्दिरे विलसद्रामनिष्ठाय वायुपुत्राय मङ्गलम् गायन्तं राम रामेति भक्तं तं रक्षकाय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम् विश्वलोकसुरक्षाय विश्वनाथन्ताय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम् अश्वद्वानररूपाय वायुपुत्राय धीमते अञ्जनीगर्भजाताय आञ्जनेयाय मङ्गलम् सूर्यशिष्याय शूराय सूर्यकोटिप्रकाशिने सुरेन्द्रादिभिर्वन्द्याय आञ्जनेयाय मङ्गलम् रामसुग्रीवसन्धात्रे रामायार्पितचेतसे रामनामैकनिष्ठाय राममित्राय मङ्गलम् मनोजवेनगन्त्रे च समुद्रोल्लङ्घनाय च मेनाकार्चितपादाय रामदूताय मङ्गलम् निर्जितसुरसायास्मै संहृतसिंहिकाशवे लङ्किनी गर्वभङ्गाय रामदूताय
रामदूताय मङ्गलम् हृतलङ्केशवर्गाय लङ्कादहनकारिणे सीताशोकविनाशाय रामदूताय मङ्गलम् भीभत्सरणरङ्गाय दुष्टदैत्यविनाशिने रामलक्ष्मणवाहाय रामभृत्याय मङ्गलम् धृतसञ्जीवहस्ताय कृतलक्ष्मणजीविने भृतलङ्कासुरार्ताय रामभटाय मङ्गलम् जानकी रामसन्धात्रे जानकील्लादकारिणे हृतप्रतिष्ठितरामाय रामदासाय मङ्गलम् रम्ये धर्मपुरीक्षेत्रे नृसिंहस्य च मन्दिरे विलसद्रामनिष्ठाय वायुपुत्राय मङ्गलम् गायन्तं राम रामेति भक्तं तं रक्षकाय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम् विश्वलोकसुरक्षाय विश्वनाथनुताय च श्रीप्रसन्नाञ्जनेयाय वरदात्रे च मङ्गलम्